अथ श्रीदेव्या कवचम्। अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता। अङ्गन्यासोक्तमातरो बीजं दिग्बन्धदेवतास्तत्त्वम्। श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरण्णाम्। यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकम्। देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी। तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम्। पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च। सप्तमं कालरात्रीति महागौरीति चाष्टमम्। नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिता। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे। विषमे दुर्गमे चैव भयार्ता शरणं गता। नातेषां जायते किञ्चिदशुभं रणसङ्कटे। नापदं तस्य पश्यामि शोकदुःखभयं न हि। यस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। ये त्वां स्मरन्ति देवेशि रक्षसे तान्न संशय। प्रेतसन्था तु चामुण्डा वाराहि महिषासना। ऐन्द्री गजसमारूढा वैष्णवी गरुडासना। माहेश्वरी वृषारूढा कौमारी शिखवाहना। लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया। श्वेतरूपधरा देवी ईश्वरी वृषवाहना। ब्राह्मी हंससमारूढा सर्वाभरणभूषिता। इत्येता मातरः सर्वा सर्वयोगसमन्विता। नानाभरणशोभाढ्या नानारत्नोपशोभिता। दृश्यन्ते रथमारूढा देयः क्रोधसमाकुला। शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधम्। खेटकं तोमरं चैव परशुं पाशमेव च। कुन्तायुधं त्रिशूलं च शारङ्गमायुधमुत्तमम्। दैत्यानां देहनाशाय भक्तानामभयाय च। धारयन्त्यायुधानित्थं देवानां च हिताय वै। नमस्ते अस्तु महारौद्रे महाघोरपराक्रमे। महाबले महोत्साहे महाभय इनाशिनि। त्राहि मां देदि दुष्प्रेक्षे शत्रूणां भयवर्धिनि। प्राच्यां रक्षतु मामेन्द्री आग्नेयामग्निदेवता। दक्षिणे वतु वाराहि नैरत्यां खर्गधारिणी। प्रतीच्यां वारुणी रक्षेद्दवायां या मृगवाहिनी। उदीच्यां पातु कौमारी ऐशान्या शूलधारिणी। ऊर्ध्वं ब्रह्माणि मे रक्षेदधस्ताद्वैष्णवी तथा। एवं दश दिशो रक्षेच्चामुण्डा शववाहना। जया मे चाग्रतः। पातु विजया पातु पृष्ठत। अजिता वामपार्श्वे तु दक्षिणे चापराजिता। शिखामुद्योतिनि रक्षेदुमामूर्ध्नि व्यवस्थिता। मालाधरी ललाटे च भ्रुवौ रक्षेद्यशस्विनी। त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके। शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी। कपोलौ कालिका रक्षेत्कर्णमूले तु शाङ्करी। नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका। अधरे चामृतकला जिह्वायां च सरस्वती। दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका। घण्टिकां चित्रघण्टा च मगणनाया च तालुबे। तानच्चे च भुवन्द्रच्चेट वाजुन्नु सर्वमङ्गमम्। टीकायां भक्तकानि च पुष्टवं शर्धनर्दरी। नीलग्रीवा बहिकण्ठे नलिकां नलकुबरी। स्कन्धयो खङ्गिनी रक्षेद्बाहुमे वज्रधारिणी। हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीषु च। नखाञ्चूलेश्वरी रक्षेत् कुक्षो रक्षेत् कुलेश्वरी। स्तनौ रक्षेन्महादेवी मनशोकविनाशिनी। हृदये ललिता देवी उदरे शूलधारिणी। नाभौ च कामिनी रक्षेद्गुह्यं गुह्येश्वरी तथा। पूतना कामिका मेरम्बुदे महिषवाहिनी। कट्यां भगवती रक्षेज्जानुनि विन्ध्यवासिनी। जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी। गुल्फयो नारसिंही च पादपृष्ठे तु तैजसी। पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी। नखान्दंष्ट्रकरालि च केशाश्चैवोर्ध्वकेशिनी। रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा। रक्तमज्जावसामांसान्यस्थिमेदासि पार्वती। अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणिस्तथा। ज्वालामुखी नखज्वालां भेद्या सर्वसन्धिषु। शुक्रं ब्रह्मणि मे रक्षेच्छायां छत्रेश्वरी तथा। अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी। प्राणापानौ तथा व्यानमुदानं च समानकम्। वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना। रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी। सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा। आयुरक्षतु वाराहि धर्मं रक्षतु वैष्णवी। यशकीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी। गोत्रन्द्राणि मे रक्षेत् पशुं मे रक्ष चण्डिके। पुत्रान् रक्षे महालक्ष्मीर्भार्यान् रक्षतु भैरवी। पन्थानं सुपथा रक्षेन्मार्गं क्षेमकरी तथा। राजद्वारे महालक्ष्मीर्विजया सर्वतस्थिता। रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु। तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी। पद्मेकं न गच्छेत्तु यदिच्छेच्छुभमात्मनः। कः चेनानृतो नित्यं यत्र यत्रैर्गच्छति। तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः। यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम्। परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान्। निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। त्रैलोक्ये तु भवेत् पूज्यः कवचेनाहृतः पुमान्। इदं तु देह्या कचं देवानामपि दुर्लभम्। यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः। दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः। जीवेद्वर्षशतं साग्रमपमृत्युविवर्जितः। नश्यन्ति व्याधयः सर्वे लूतादिस्फोटकादयः। स्थावरं जङ्गमं चैकृत्रिमं चापि यत्तिशम्। अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले। भूचराः खेचराश्चैव जलजाश्चोपदेशिका। सहजा कुलजा माला डाकिनी शाकिनी तथा। अन्तरिक्षचरा घोरा डाकिन्यश्च महाबला। ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा। ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादया। नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते। मानोन्नतिर्भवेद्राज्ञस्तेजोवृद्धिकरं परम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा। यावद्भूमण्डलं धत्ते सशैलवनकाननम्। तावत् तिष्ठति मेदिन्या सन्तति पुत्रपौत्रिकी। देहान्ते परमं स्थानं यत् सुरैरपि दुर्लभम्। प्राप्नोति पुरुषो नित्यं महामाया प्रसादथ। लभते परमं रूपं शिवेन सह मोदते। ओमिति देव्या कवचं सम्पूर्णम्।